नमो नमः। अहम् ईशा शुक्लः सर्वेषां हिन्दुजनानां कृते श्रीकृष्णजन्मोत्सवस्य शुभदिने भूरि भूरि शुभेच्छा ददामि। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। देवकी तथा वसुदेवस्य अष्टम पुत्र अर्थात श्री कृष्ण तस्य जन्म कारावासे अभवत्। प्राचीन काले अपि कर्मयोगस्य आचरणं द्वारा श्री कृष्ण समग्र विश्वस्य पथदर्शनं कृतवान्। मथुरायाः राजा कंसस्य अत्याचारस्य उत्तरं श्री कृष्ण गोकुलस्य गोपबन्धूनां संगठनद्वारा दत्तवान्। सः गौसंवर्धनस्य मन्त्र अपि दत्तवान्। सः दधिचौरी घटनाश आदि लीलाम् अपि कृतवान्। प्राचीनकाले गोकुल उपरि ये दानवाः अत्याचार कृतवन्तः ते सर्वेषां विनाशं कृतवान् तथा च सामाजिक क्रांति आनीतवान्। श्री कृष्ण अति उत्तम बंसीवादकः अपि आसीत्। यदा यदा सः बंसीवादनं करोति स्म तदा सर्वे कृष्णप्रेमिणः गोधनः गोपयः सर्वे मन्त्रमुग्धाः आनन्दिता च जाता। महाभारतस्य धर्मयुद्धे विषादयुक्त अर्जुनस्य पथदर्शनं कृत्वा श्रीकृष्ण श्रीमद्भगवद्गीतायाः अद्वितीय उपदेशं दत्तवान्। अतः पूर्णपुरुषोत्तम योगेश्वर भगवान् श्रीकृष्णस्य शुभजन्मोत्सवे अस्माभिः राष्ट्ररक्षणस्य धर्मरक्षणस्य संस्कृत उत्थानस्य च शुभसङ्कल्पाः करणीयाः। जयतु संस्कृतं, जयतु भारतं। जय श्री कृष्ण।